श्री आञ्जनेय द्वादशनाम स्तोत्रम्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः, रामेष्टो फल्गुणसखः पिङ्गाक्षो मितविक्रमः, उदती क्रमणस्यैव सीताशोकविनाशकः, लक्ष्मणो प्राणदाता च दशग्रीवस्य दर्पः, द्वादशैतानि नामानि कपिदृश्ये महात्मनो, स्वापकाले पठे नित्यं यात्राकाले विशेषतः, तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः, रामेष्टो फल्गुणसखः पिङ्गाक्षो मितविक्रमः, उदती क्रमणस्यैव सीताशोकविनाशकः, लक्ष्मणो प्राणदाता च दशग्रीवस्य दर्पः, द्वादशैतानि नामानि कपिदृश्ये महात्मनो, स्वापकाले पठे नित्यं यात्राकाले विशेषतः, तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः, रामेष्टो फल्गुणसखः पिङ्गाक्षो मितविक्रमः, उदती क्रमणस्यैव सीताशोकविनाशकः, लक्ष्मणो प्राणदाता च दशग्रीवस्य दर्पः, द्वादशैतानि नामानि कपिदृश्ये महात्मनो, स्वापकाले पठे नित्यं यात्राकाले विशेषतः, तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः, रामेष्टो फल्गुणसखः पिङ्गाक्षो मितविक्रमः, उदती क्रमणस्यैव सीताशोकविनाशकः, लक्ष्मणो प्राणदाता च दशग्रीवस्य दर्पः, द्वादशैतानि नामानि कपिदृश्ये महात्मनो, स्वापकाले पठे नित्यं यात्राकाले विशेषतः, तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः, रामेष्टो फल्गुणसखः पिङ्गाक्षो मितविक्रमः, उदती क्रमणस्यैव सीताशोकविनाशकः, लक्ष्मणो प्राणदाता च दशग्रीवस्य दर्पः, द्वादशैतानि नामानि कपिदृश्ये महात्मनो, स्वापकाले पठे नित्यं यात्राकाले विशेषतः, तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः, रामेष्टो फल्गुणसखः पिङ्गाक्षो मितविक्रमः, उदती क्रमणस्यैव सीताशोकविनाशकः, लक्ष्मणो प्राणदाता च दशग्रीवस्य दर्पः, द्वादशैतानि नामानि कपिदृश्ये महात्मनो, स्वापकाले पठे नित्यं यात्राकाले विशेषतः, तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः, रामेष्टो फल्गुणसखः पिङ्गाक्षो मितविक्रमः, उदती क्रमणस्यैव सीताशोकविनाशकः, लक्ष्मणो प्राणदाता च दशग्रीवस्य दर्पः, द्वादशैतानि नामानि कपिदृश्ये महात्मनो, स्वापकाले पठे नित्यं यात्राकाले विशेषतः, तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः, रामेष्टो फल्गुणसखः पिङ्गाक्षो मितविक्रमः, उदती क्रमणस्यैव सीताशोकविनाशकः, लक्ष्मणो प्राणदाता च दशग्रीवस्य दर्पः, द्वादशैतानि नामानि कपिदृश्ये महात्मनो, स्वापकाले पठे नित्यं यात्राकाले विशेषतः
तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः रामेष्टफलगुणसगः पिङ्गाक्षोमितविक्रम उदती क्रमणस्यैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपिदृश्ये महात्मनो स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः रामेष्टफलगुणसगः पिङ्गाक्षोमितविक्रम उदती क्रमणस्यैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपिदृश्ये महात्मनो स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः रामेष्टफलगुणसगः पिङ्गाक्षोमितविक्रम उदती क्रमणस्यैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपिदृश्ये महात्मनो स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः रामेष्टफलगुणसगः पिङ्गाक्षोमितविक्रम उदती क्रमणस्यैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपिदृश्ये महात्मनो स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः रामेष्टफलगुणसगः पिङ्गाक्षोमितविक्रम उदती क्रमणस्यैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपिदृश्ये महात्मनो स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः रामेष्टफलगुणसगः पिङ्गाक्षोमितविक्रम उदती क्रमणस्यैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपिदृश्ये महात्मनो स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः रामेष्टफलगुणसगः पिङ्गाक्षोमितविक्रम उदती क्रमणस्यैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपिदृश्ये महात्मनो स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः रामेष्टफलगुणसगः पिङ्गाक्षोमितविक्रम उदती क्रमणस्यैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपिदृश्ये महात्मनो स्वापकाले पठे नित्यं यात्राकाले विशेषतः
तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः रामेष्टफलगुणसगः पिङ्गाक्षोमितविक्रम उदतीक्रमणस्यैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्येदर्पः द्वादशैतानि नामानि कपिदृश्यमाहात्मनो स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः रामेष्टफलगुणसगः पिङ्गाक्षोमितविक्रम उदतीक्रमणस्यैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्येदर्पः द्वादशैतानि नामानि कपिदृश्यमाहात्मनो स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः रामेष्टफलगुणसगः पिङ्गाक्षोमितविक्रम उदतीक्रमणस्यैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्येदर्पः द्वादशैतानि नामानि कपिदृश्यमाहात्मनो स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः रामेष्टफलगुणसगः पिङ्गाक्षोमितविक्रम उदतीक्रमणस्यैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्येदर्पः द्वादशैतानि नामानि कपिदृश्यमाहात्मनो स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः रामेष्टफलगुणसगः पिङ्गाक्षोमितविक्रम उदतीक्रमणस्यैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्येदर्पः द्वादशैतानि नामानि कपिदृश्यमाहात्मनो स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः रामेष्टफलगुणसगः पिङ्गाक्षोमितविक्रम उदतीक्रमणस्यैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्येदर्पः द्वादशैतानि नामानि कपिदृश्यमाहात्मनो स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः रामेष्टफलगुणसगः पिङ्गाक्षोमितविक्रम उदतीक्रमणस्यैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्येदर्पः द्वादशैतानि नामानि कपिदृश्यमाहात्मनो स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः रामेष्टफलगुणसगः पिङ्गाक्षोमितविक्रम उदतीक्रमणस्यैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्येदर्पः द्वादशैतानि नामानि कपिदृश्यमाहात्मनो स्वापकाले पठे नित्यं यात्राकाले विशेषतः
तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः रामेष्टो फल्गुणसगः पिङ्गाक्षोमितविक्रम उदती क्रमणस्यैव सीताशोकविनाशकः लक्ष्मणो प्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपिध्रस्य महात्मनो स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः रामेष्टो फल्गुणसगः पिङ्गाक्षोमितविक्रम उदती क्रमणस्यैव सीताशोकविनाशकः लक्ष्मणो प्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपिध्रस्य महात्मनो स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः रामेष्टो फल्गुणसगः पिङ्गाक्षोमितविक्रम उदती क्रमणस्यैव सीताशोकविनाशकः लक्ष्मणो प्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपिध्रस्य महात्मनो स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः रामेष्टो फल्गुणसगः पिङ्गाक्षोमितविक्रम उदती क्रमणस्यैव सीताशोकविनाशकः लक्ष्मणो प्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपिध्रस्य महात्मनो स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः रामेष्टो फल्गुणसगः पिङ्गाक्षोमितविक्रम उदती क्रमणस्यैव सीताशोकविनाशकः लक्ष्मणो प्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपिध्रस्य महात्मनो स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः रामेष्टो फल्गुणसगः पिङ्गाक्षोमितविक्रम उदती क्रमणस्यैव सीताशोकविनाशकः लक्ष्मणो प्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपिध्रस्य महात्मनो स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः रामेष्टो फल्गुणसगः पिङ्गाक्षोमितविक्रम उदती क्रमणस्यैव सीताशोकविनाशकः लक्ष्मणो प्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपिध्रस्य महात्मनो स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः रामेष्टो फल्गुणसगः पिङ्गाक्षोमितविक्रम उदती क्रमणस्यैव सीताशोकविनाशकः लक्ष्मणो प्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपिध्रस्य महात्मनो स्वापकाले पठे नित्यं यात्राकाले विशेषतः
तस्य मृत्युभयानास्ति सर्वतः विजयी भवेत्। श्री आञ्जनेय 12 नाम स्तोत्रम् सम्पूर्णम्।